पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। अस्तु, नमस्ते। अद्य वयं संस्कृतवाङ्मयपरिचयः तत्र स्वप्नवासवदत्तम् इति नाटकं, तस्य विषये गतवर्गे मध्ये कट् अभवत्, अतः इदानीं नाटकविषये श्रुत्वा वयम् अग्रे गच्छामः। स्वप्नवासवदत्त नाटकस्य लेखकः भासः, कविः भासः। सः अपि बहु प्रसिद्धः कविः, कालिदासतुल्य कविः। तस्य कालः 300 वर्षेभ्यः पूर्वं, 300 BC, भगवान् बुद्धस्य समकालीनः भासः। भासस्य विषये बहु कृतिः वयं बहुकालपर्यन्तं न प्राप्तवन्तः। तस्य कृतीनां विषये वयम् अन्यकवीनां द्वारा वयं ज्ञातवन्तः। कालिदासः तस्य नाटके मालविकाग्निमित्रम् इति तस्य प्रथमं नाटकं, तत्र सः वदति, भासः अनन्तरं सौमिल्लः अनन्तरं कविपुत्रः इति प्रसिद्धकवीनां वयं स्मरणं कुर्मः, महान् सन्तोषः। किन्तु मम सदृशः सामान्यकवीनां नाटकमपि द्रष्टुं जनाः आगच्छन्ति वा इति सः स्वयम् आरम्भे मालविकाग्निमित्रं नाटके वदति। ततः वयं जानीमः भासः प्रसिद्धकविः इति। अनन्तरम् अस्माकं भाग्यं वयं सर्वं प्राप्तवन्तः 100 वर्षेभ्यः पूर्वं। तदपि एकः उत्तमविषयः। कथम् इत्युक्ते, केरळमध्ये एकः विषयः अस्ति, कूडियाट्टम् इति। कूत्, तमिळ् मध्ये कूत्, शङ्ककालतः कूत् अस्ति। तत्र केरळमध्ये अस्माकं संस्कृतनाटकसभामपि मिलित्वा कूत्तुशैल्या कूडियाट्टं मन्दिरेषु भवति। तत्र भासस्य नाटकानि सन्ति। अनन्तरम् एकः गणपति इति एकः गणपतिशास्त्रीमहोदय अन्वेषणं कृत्वा तालपत्राणि स्वीकृतवान्। अतः पूर्णतया स्वप्नवासवदत्त नाटकं वयं प्राप्तवन्तः। तत्र 6 अङ्काः सन्ति। तत्र 6 अङ्काः, एकः आक्ट्, सामान्यतः आक्ट् इति वदन्ति किल। भासेन 13 नाटकानि रचितानि, 13 नाटकानि। तेषु स्वप्नवासवदत्तं नाटकम् अत्यन्तं प्रसिद्धम्, उत्कृष्टनाटकम्। अत्र वास्तविककथा,
उदयनः राजा, वत्स राज्यस्य राजा। वत्सराज्ये कौसुम्बी तस्य राजधानी, तद् अलाहाबाद् समीपे अस्ति। तत्रत्य राजा उदयनः। अनन्तरम् उदयनं बुद्धभगवान् तस्य सभां गत्वा तेन सह बहुवारं मिलितवान्। बुद्धप्रचारार्थं सहायम् आवश्यकम् इति। सः अपि बौद्धमत अनुसारी आसीत् उदयनः। एतत् सर्वं किमर्थं वदामि इत्युक्ते स्वप्नवासवदत्त कथा काल्पनिकी कथा न, एक इतिवृत्तं। किञ्चित् नाटकार्थं किमपि योजनं भवितुम् अर्हति, किन्तु वास्तविककथा। तेषाम् एक धम्म इति वदन्ति, तत्रापि लेखनमस्ति। उदयनः वासवदत्ता द्वयोः विवाहविषये अत्र लेखनमस्ति बौद्धमतसाहित्ये। अस्तु, इदानीं नाटकं प्रति प्रविशामः। कथा, नाटकस्य कथा उदयनः। नाटकं शृङ्गाररसप्राधान्य कथा। उदयनः राजा, तस्य एक घोषवती इति दिव्य वीणा आसीत्। तेन वादयितुम् एषः बहु समर्थः उदयनः। एषः घोषवतीं वीणां वादयति चेत् दुष्टमृगाः अपि बहु शान्तिं प्राप्नुवन्ति। यथा एषः वदति तथा कार्यं कुर्वन्ति। तादृशः बहु सामर्थ्यशाली। अत्र समीपे अन्येकराज्यम् अवन्तिराज्यम्। अवन्ति तस्य राजधानी उज्जयिनी। तस्य राजा प्रद्योतः। तस्य मन्त्री श्रुतवान् एतस्य सामर्थ्यम्। अतः मन्त्री किं कृतवान्, कपटरीत्या उदयनस्य ग्रहणं कृतवान्, अत्र नीतवान्। कुत्र नीतवान्? उज्जयिनीं नीतवान्। एषः बन्धः जातः। केन कारणेन नीतवान् इत्युक्ते प्रद्योतः राजः, तस्य एका पुत्री वासवदत्ता, तस्याः कृते वीणा पाठयितुं, वीणावादनं ये सर्वं वीणा अभ्यासं कारयितुम् एतं सः नीतवान्। अत्र उदयनः तस्य मन्त्री यौगन्धरायणः, वत्सप्रदेशस्य कौसुम्बी तस्य मन्त्री, सः कथञ्चित् एतं बहिः आनेतव्यम् इति प्रयत्नं कृतवान्। एकवारं प्रयत्नं कृतवान्, एकगजं प्रेषितवान्। यदा उदयनः वादयति, वीणां वादयति, सः गजः बहु शान्तिं भवति। अनन्तरं तस्य उपरि एषः उपविश्य बहिः आगन्तुं शक्नोति इति कपटरीत्या एकं गजं प्रेषितवान् यौगन्धरायणः। किन्तु एषः आगन्तुं न इष्टवान्। कः? उदयनः। तत्र एव उज्जयिनी राजभवने एव तस्य वासस्य इष्टं जातं। कारणं वासवदत्ता। तस्याः उपरि एतस्य प्रेम आगतं, लव्। अतः कथञ्चित् ताम् अहं परिणयामि इति मनसि इच्छा। किन्तु तस्याः अपि अनुमतिः आवश्यकं किल। अतः लव् चलति। मन्दं मन्दं तस्याः मन आकर्षणं करणीयं, तावत्पर्यन्तम् अहम् अत्रैव भवामि इति तस्य चिन्तनम्। अतः किमपि न अभवत्, अत्रैव स्थितवान्। किन्तु यौगन्धरायणः अस्माकं राजा, सः अत्र वत्सप्रदेशे भवतु, राज्यपालनम् आवश्यकम् इति विचिन्त्य पुनः कथञ्चित् सम्पर्कं कृत्वा
उदयनम् अनन्तरम् अत्र वासवदत्ता सहितं बहिः आनीतवान्। वासवदत्ता अपि इष्टवती एतं केन कारणेन किञ्चित् सम्बन्धः जातः, सः अपि उत्तमतया वादयति, अनन्तरं राजा इति कारणात् अस्तु किमपि भवतु सः एलौप् कृतवान्। प्रद्योतः न ज्ञातवान् एतत् सर्वम्, ईदृशकार्यं चलति इति। अस्तु अत्र आगतवान्, अनन्तरम् अत्र आगत्य विवाहः अभवत्। कुत्र? कौसम्बी। कौसम्बी तु वत्सराज्यस्य राजधानी। विवाहात् परं किं जातम्? उदयनः सर्वदा तस्याः पृष्ठभागे एव गच्छति। वासवदत्ता एव तावत् प्रेम शृङ्गाररसः एव, राज्यपरिपालनं न करोति। तस्मिन् अवसरे तस्य एकः शत्रुः आरुणिः, सः किं कृतवान्? आक्रमणं कृतवान्, अनन्तरं कौसम्बीं प्राप्तवान्। कौसम्बीतः यौगन्धरायणः, अनन्तरम् उदयनः, अनन्तरं वासवदत्ता सर्वे पलायनं कृतवन्तः अन्य वनं प्रति, अन्य तेषां ग्रामं प्रति। लावणकम् इति एकं ग्रामं गतवन्तः। यौगन्धरायणस्य मनसि सः देशभक्तः, इदानीं जयं प्राप्तव्यम्, अस्माकं राज्यम् इदानीं नष्टं जातं, वत्सराज्यं नष्टम्, अतः पुनः प्राप्तव्यम्, अतः किमपि करणीयम् इति तस्य मनसि चिन्तनं, किं कुर्मः इति। तदा सः एकं ज्योतिषं पश्यति। ज्योतिषः वदति, अत्र मगधराज्ये दर्शकः इति एकः राजा अस्ति। दर्शकस्य सहोदरी अस्ति पद्मावती। यः कोऽपि पद्मावतीं परिणयति, विवाहं करोति, सः चक्रवर्ती भवति इति ज्योतिषः उक्तवान्। यौगन्धरायणः चिन्तितवान्, यदा चक्रवर्ती भवितव्यं चेत् प्रथमं स्वस्य राज्यम् तस्य जयः भवितव्यम्, अतः ज्योतिषः यदा वदति सत्यमेव भवति। अतः एकः एव मार्गः अस्ति, उदयनः पद्मावतीं परिणयति चेत् सम्यक् भवति इति। एषा अस्ति किल वासवदत्ता पत्नी, तस्याः समीपे कथञ्चित् विषयं वदति। सा अपि देशभक्ता, किमपि मार्गः भवतु, अस्माकं देशस्य रक्षणम् आवश्यकम् इति। किन्तु यौगन्धरायः बुद्धिमान्, सः जानाति यावत्पर्यन्तम् अत्र वासवदत्ता तिष्ठति तावत्पर्यन्तम् उदयनः अन्यविवाहार्थम् अनुमतिमेव न ददाति, न करोति। तावत् प्रीतिः, बहु उत्कृष्टप्रेम आसीत् तस्याः उपरि, अतः अन्यपत्नीविषये तस्य चिन्तनमेव न भवति। वासवदत्ता अपि ज्ञातवती। द्वयोः मध्ये अन्य एकः तस्य मन्त्री अपि एकः चर्चा गुप्तरीत्या किं करणीयम् इति एकं प्लाट् चिन्तयन्ति। तद् भवति चेत् एव एषः अन्य महिलां परिणयति इति, पद्मावतीं परिणयति। अस्तु, प्लाट् अनन्तरं वदामि किम् इति। अत्र इदानीं ते लावणक इति एकग्रामे वासं कुर्वन्ति। तदा सामान्यतया महाराजः वा राजा वा किं करोति इत्युक्ते विनोदार्थं मृगाय गच्छन्ति, हण्टिङ्ग् इति वदन्ति किल, मृगाय गच्छन्ति। एकदिनम् उदयनः तस्य परिवारसहितं सैनिके अन्यसैनिकाः भटाः तैः सहितं वनाय गच्छति। अस्तु, तदा किं भवति इत्युक्ते लावणकग्रामे यत्र येषां वासः आसीत् तस्य ज्वलनं भवति, अग्निः भवति।
यदा सायङ्काले सः प्रत्यागमिष्यति तदा तत्रत्य एतेषाम् एकं मन्त्री एव तस्य नाम रुम्नवान् इति तस्य नाम रुम्नवान् सः अपि मन्त्री एव सः उक्तवान् अग्नि अभवत् कुटीरं दग्धः जातः तस्मिन् समये वासवदत्ता प्रकोष्ठस्य अन्तः आसीत् तस्याः रक्षणार्थं यौगन्धरायः अपि अन्तः धावितवान् किन्तु बहिः आगमनात् पूर्वं एतद् अधः पतितं मच्छति अतः मृताः द्वयमपि दिवं गतौ इति उक्तवान् उदयनस्य समीपे अतः उदयनस्य बहु दुःखं सामान्यदुःखं महद्दुःखं किं करोति अस्तु अग्रे कथा गच्छति अत्र वास्तविकतया किम् अभवत् इत्युक्ते द्वयोः किमपि मरणं न जातं बहिः गतवन्तः बहिः सुरक्षितमेव ते एव ईदृशं प्लान् कृतवन्तः वासवदत्ता एका महिला इदानीं राज्ञी न अनन्तरं यौगन्धरायः इदानीं मन्त्री न सः एकं वेषं धरति मुनिवेषं धरति अतः अत्र वने गच्छति तत्र पद्मावती अपि पद्मावती आगतवती किमपि कुटुम्बकार्यं पूजा ऋषिगृहं मुनिगृहम् आगतवती अत्र द्वयोः अपि वासः तत्र वनेषु मुनीनाम् आश्रमं भवति ऋषीणां तत्र समानाश्रमे एतस्य यौगन्धरायः इदानीं मुनिः अनन्तरम् एषा सहोदरी का वासवदत्ता तत्र वासः अनन्तरम् अत्र पद्मावती अपि मगधराज्यतः सा अपि आगतवती किमपि कार्यम् अतः तत्र मेलनं भवति तदा एषः प्रार्थना तत्र पृच्छन्ति किमपि इच्छति चेत् वदतु इति सा राणी किल अतः वदति पद्मावती सहोदरी एतस्य राज्ञः सहोदरी दर्शकस्य सहोदरी यौगन्धरायः सः इदानीं मुनिः सः प्रार्थनां करोति मम सहोदरी भवती तां नयतु तस्याः रक्षणं करोतु इति प्रार्थितवान् अस्तु अहं करोमि इति स्वीकृतवती अत्र सा मगधराज्यं गतवती मगधराज्यस्य राजधानी अत्र पाटलीपुत्रसमीपे तस्य एकं नाम अपि अस्ति तस्मिन् काले गिरिवज्रम् इदानीं राजगिरि इति वदन्ति तदेव राजधानी मगधराज्यस्य अत्र नयति इदानीं राजभवने वासवदत्ता इदानीं वासवदत्ता न तस्य अन्यनाम अवन्तिका इति नाम्ना तत्र वासं करोति सेविका पद्मावत्याः सेविका पद्मावतीं सा मनपरिवर्तनं करोति उदयनस्य विषये वदति अधिकम् उदयनः ईदृशः अस्ति भवती तां परिणयति चेत् बहु उत्तमं भवति ईदृशं किञ्चित् कोक्सिङ्ग् करोति तस्याः मनसि दुःखं भवति किन्तु तथापि तस्य इच्छा अस्माकं देशस्य रक्षणम् आवश्यकम् इति एकदिनं एषा यौगन्धरायणतः ज्ञातवती इदानीम् उदयनस्य अनन्तरं पद्मावत्या तत् विवाहः भविष्यति अद्य एव निश्चिताम्बूलं भवति अद्य एव विवाहः इति सूचितवान् एषा ज्ञातवती किन्तु अदृच्छया एषा वासवदत्ता एव पद्मावतीं वदति भवत्याः विवाहः उदयेन सह भविष्यति इति भवती अहं न ज्ञातवान् भवती कथं ज्ञातवती इति पृच्छति अदृष्टवशात् तस्मिन् समये एव तस्य एकः विदूषः आगच्छति अथवा दूतः आगच्छति
दर्शकः राजा उक्तवान् भवत्याः विवाहः इदानीं निश्चितः उदयन राज्ञा सह, अतः अद्य एव निश्चिताम्बूलम्, अद्य एव विवाहः भवति इति वदति, अतः सा रक्षिता भवति। अस्तु, विवाहः अभवत्। अत्र इदानीं तस्य राज्यं तु नास्ति, उदयनः राज्यं, कौशम्बी तु इदानीम् अत्र आरुणि अत्र पालनं करोति, अत्र एव तस्य वासः। एकदिनं तस्याः ज्वरः, अस्वस्था, कस्याः पद्मावत्याः अस्वस्था, सः ज्ञातवान् सा अस्वस्था अस्ति, अतः तस्याः प्रकोष्ठं प्रति सः आगच्छति, कः उदयनः। किन्तु तस्मिन् समये सा तत्र न आसीत्, पद्मावती इदानीं पत्नी, द्वितीया पत्नी तत्र न आसीत्। एषः अत्र उपविशति, निद्रा आगच्छति, निद्रां करोति, आच्छादनं कृत्वा निद्रां करोति। तदा वासवदत्ता अत्र प्रविशति प्रकोष्ठं, सा चिन्तयति पद्मावती एव अत्र शयनं करोति, तस्याः सेविका किल, सेवनं करणीयम् इति ता तत्र आगत्य समीपे उपविशति। तदा उदयनः स्वप्ने हे वासवदत्ते, हे वासवदत्ते इति वदति। तस्य मनसि पूर्णतया अत्र एकः भावः अस्ति, मनसि वासवदत्ताविषये प्रेम अस्ति, सः वदति। तदा एव अवन्तिका, या वासवदत्ता, अवन्तिका अवगतवती अत्र पद्मावती न उदयनः अस्ति इति। सा झटिति धावति, धावनसमये जागृतः भवति सः उदयनः तं पश्यति, सः अवगतवान् एषा वासवदत्ता धावति, झटिति तां गृहीतुं सः अपि धावति, किन्तु कथञ्चित् सा एस्केप् कृतवती। तस्मिन् समये एकः विदूषकः आगच्छति, विदूषकः पृच्छति किं न इदानीं वासवदत्तां दृष्टवान्, वासवदत्ता इदानीम् अत्र धावति सर्वम् उक्तवान्। अरे वृत्तान्तं वदतु, किं जातं? न एवम् उक्तवान्, अत्र आगतवान्, अनन्तरं निद्रा अभवत्, निद्रामध्ये स्वप्नः अभवत्, स्वप्नमध्ये वासवदत्ता, अनन्तरं जागृतवान्, अनन्तरमपि अहं दृष्टवान् अत्र वासवदत्ता। न सः उक्तवान्, चिन्ता मास्तु, भवता स्वप्नमध्ये एव भवान् वासवदत्तां दृष्टवान्, अनन्तरम् अत्र या धावितवती सर्वं स्वप्ने एव, किमपि जागृतं नास्ति इति कथञ्चित्। अस्तु गच्छति, ओ एवं वाति। इदानीं दर्शकः सहायं करोति युद्धार्थम्, अत्र युद्धं प्रचलति, पुनः राज्यं प्राप्तं, कौशम्बी प्राप्तं, वारुणी पराजितः, सर्वे तत्र इदानीं गच्छन्ति, कुत्र? कौशम्बीं प्रति। इदानीं तु राज्यं प्राप्तं, एषः सहायं कृतवान् स्वस्य सेनाम् उपयुज्य। तदा अत्र उज्जयिनी, अवन्तिका एव एषा, प्रद्योतः द्यूतत्रयं वा चतुष्टयं वा प्रेषयति, तत्र ते आगच्छन्ति, कुतः? अत्र अवन्तितः, अत्र उदयनः अपि अस्ति, पार्श्वे पद्मावती अपि अस्ति। तदा प्रद्योतस्य दूताः आगच्छन्ति, तदा तस्य समीपे वदन्ति, उदयनस्य समीपे, भोः इदानीं प्रद्योत राज्ञ महाराजस्य किमपि कोपः नास्ति, इदानीं सर्वं समाधानं भवतु, वास्तविकरीत्या भवन्तमेव दातुं परिणेतुं वासवदत्तायाः विवाहः भवता सह एव भवितव्यम् इति तस्य चिन्तनम् आसीत्, किन्तु भवान् तद् न ज्ञातवान्। अनन्तरं वासवदत्ता अपि न ज्ञातवती, द्वौ अपि पलायनं कृतवन्तौ इति कारणात् तस्य दुःखं, कोपः सर्वम्। इदानीं
सर्वं नष्टम्, इदानीं किमपि नास्ति इति सूचनार्थम् आगतवान्। अनन्तरं तस्य मनसि भवानेव आसीत् इति एकं प्रमाणम् आवश्यकं। तद् प्रमाणमपि अहम् आगतवान्। अत्र एकं चित्रं रचितवान् सः अन्य एक चित्रकारद्वारा। अत्र वासवदत्ता अस्ति, अनन्तरम् उदयनः अस्ति, ददाति चित्रम्। अत्र एषः अपि पश्यति, एषः तो जानाति वासवदत्ता, किन्तु पद्मावती पश्यति, सा अवन्तिका मम सेविका इति वदति। ओ एवं वा बहिः आगतम्। तस्मिन् समये यौगन्धरायणः मुनि किल, मुनिवेषं धृत्वा आगच्छति। अहम् इदानीं मम सहोदरीं नेतुम् इच्छामि, वासवदत्ता न वदति, अतः अवन्तिकां मम समीपे प्रेषयतु इति प्रार्थनां करोति। इदानीं द्वयोः मध्ये अवगतम्। अनन्तरम् अत्र वासवदत्ता आनयति, वासवदत्ता सर्वम् उक्तवती। अनन्तरम् एषः यदा आगच्छति तदा न पर्याप्तम्, इदानीं वयं सर्वं जानीमः इति उक्तवन्तः। एषः यौगन्धराय अपि तस्य वेषं सर्वं निष्कासयति। सः यौगन्धरायः इति मन्त्री एव। अनन्तरं सः क्षमां प्रार्थयति, यत् सर्वं केवलं मया न कृतम्। अनन्तरं तस्याः अपि अनुमतिः, वासवदत्तायाः अपि अनुमतिः अस्ति, अस्माकं देशरक्षणार्थं वयं कृतवन्तः इति सः वदति। अनन्तरम् इदानीं प्रद्योतः आगतवान् किल, अतः प्रद्योतः अपि इदानीं जानाति एषा न मारिता, मरणं न जातं, जीवति इति। अतः सर्वे मम उज्जयिनी आगच्छन्तु इति प्रार्थना भवति। ते अतः सर्वे उज्जयिनीं प्रति सन्तोषेण गच्छन्ति। सर्वम् इदानीं समाधानं भवति। तदेव कथावस्तु, कथा तत्र समाप्ता भवति। अति उत्तम तत्र प्लाट् अस्ति। अनन्तरम् एकैक टर्न् आफ् इवेण्ट्स् अस्ति। एकैकवारं सर्वं पठनीयम्। अनन्तरं बहुवर्षेभ्यः पूर्वं रचितम् एकं नाटकम् अद्य वयं पठामः चेत् बहु आनन्दविषयः। इदानीन्तनकाले सिनेमा मध्ये कीदृशम् एतद् टर्न् आफ् इवेण्ट्स् भवति, तादृशं तत्रापि अभवत् इति अस्माकं सन्तोषस्य विषयः। अस्तु, वयम् अग्रे गच्छामः। अग्रे कथा, पुनः एका कथा। अहं कथां पठामि, यदा कदापि कट् भवितुम् अर्हति। दैवमेव परम्। एकः अहितुण्डिकः आसीत्। सः सर्पान् गृहीत्वा जीवनं करोति स्म। अत्र स्म प्रयोगः अस्ति। एकदा सः एकं सर्पम् आनयति। अहितुण्डिकः, अहिः इत्युक्ते सर्पः। अहितुण्डिकः इति एकः सर्पं गृह्णाति, अनन्तरं सर्पं दर्शनं कृत्वा जीवनं करोति। तमिळ् भाषायां पाम्बाट्टि इति वदामः, सः एव अहितुण्डिकः। एकदा सः एकं सर्पम् आनयति, सर्पं पेटिकायां स्थापयति च। प्रतिदिनं सर्पस्य प्रदर्शनं करोति, जीवनं करोति। कदाचित् अहितुण्डिकः अन्यं ग्रामम् अगच्छत्। तस्य पत्नी पुत्राः अपि अगच्छन्। सर्पः पेटिकायाम् एव बद्धः आसीत्। 5 दिनानि अभवन्। अहितुण्डिकः न आगच्छत्। सर्पस्य आहारः एव नास्ति। सः पेटिकातः बहिः गमनाय प्रयत्नम् अकरोत्। सः बुभुक्षितः आसीत्, अतः शक्तिः नास्ति, विफलः अभवत्, प्रयत्नफलं नास्ति। तदा पेटिका समीपे एकः मूषकः आगच्छत्। सः पेटिकाम् अपश्यत्। पेटिकायां भक्ष्याणि सन्ति इति मूषकः अचिन्तयत्। रन्ध्रं करोमि इति सः निश्चयम् अकरोत्। अनन्तरं सः रन्ध्रं कृत्वा अन्तः प्रवेशम् अकरोत्। मूषकः सर्पस्य मुखे एव अपतत्। सर्पः मूषकम् अखादत्। तेन रन्ध्रेण एव बहिः अगच्छत्। अहो, सर्पस्य सौभाग्यं, मूषकस्य दौर्भाग्यं। सर्पः इदानीं
भक्षणं खाद्यं किमपि आवश्यकं तस्य शक्तिः नास्ति बुभुक्षा अस्ति इति प्रार्थयति अनन्तरं बहिः गन्तुं प्रयत्नं करोमि द्वयमपि इदानीं सर्पस्य सामर्थ्ये नास्ति तदा मूषकः किं चिन्तयति अन्तः एकं भक्षणमस्ति अहं खादामि इति रन्ध्रं करोति मूषकः एव इदानीं भक्षणं भवति अनन्तरं तेन रन्ध्रेण एव सर्पः अपि बहिः आगच्छति मुञ्चः भवति अतः पश्यतु एकैकस्य विधिः सर्पस्य विधिः भोजनम् अनन्तरम् आरक्षणम् इति मोचनम् इति मूषकस्य विधिः स्वयं भक्षणं भवतु अनन्तरम् अन्येषां सहायं करोतु इति विधिः तद् विधिबलात् एव सर्वं भवति इति कथायाः सारांशः अस्तु अतः एक पदानि बहु सामान्य लघुवाक्यानि एव अधिक सामान्यपदानि उपयुज्य एव कथा अत्र लिखिता अस्ति अतः अन्यपदानि इत्युक्ते पश्यामः चेत् अहितुण्डिकः अहम् उक्तवान् अन्यसर्पः गृहीत्वा एष सामान्यपदानि एव सन्ति बद्धः आसीत् अत्र पेटिका अन्तः बद्धः भवति अनन्तरम् एषः किमर्थं बहिः गतवान् इति बन्धुजनानां गृहे किमपि एकः विवाहः तन्निमित्तं ग्रामं गतवान् तत्र एकदिन अभ्यन्तरे आगच्छामि इति चिन्तनं किन्तु तत्र किं जातम् इति वयं न जानीमः अतः अहितुण्डिकः कुटुम्बसहितं गतवान् एकदिन अभ्यन्तरे आगच्छामि इति किञ्चित् भक्षणम् अधः स्थापयित्वा सः गतवान् स्यात् अनन्तरं यदा विलम्बः जातः तस्य बुभुक्षा भवति अनन्तरं बहु कष्टं पेटिकायाम् अस्ति पेटिकातः बहिः आगन्तव्यं बहिः आगच्छति चेदेव भोजनं मिलति नो चेत् तत्र एव सर्पः मरणं प्राप्नोति इति कारणात् मरणस्य अपेक्षया किमपि करणीयम् इति चिन्तयति तन्निमित्तं प्रयत्नं करोति उदरे भक्षणं नास्ति न खादितवान् इति कारणात् सर्पः अपि तस्य शक्तिहीनः जातः शक्तिं विना कथम् एतत् रन्ध्रं कर्तुं शक्नोति न शक्नोति तस्मिन् समये एकः अदृष्टवशात् एकः मूषकः आगत्य अत्र तस्य कृते रन्ध्रं करोति अनन्तरं स्वयं तस्य भक्षणं भवति अतः इदानीं सर्पः सुरक्षितः किन्तु मूषकः तु तस्य इच्छा पूर्तिः न अभवत् मूषकः इदानीं मृतः अतः एकैकस्य विधिः यथा अस्ति तथा एव कार्यं प्रचलति इति अत्र दैवमेव परम् उत्तमं विषयः दैवम् इत्युक्ते विधिः एव विधिः अर्थे तद् दैवप्रयोगः विधिः एव बहु बलवती इति अत्र कथायाः सारांशः अत्र